अस्याग्नेः वेद उपाकर्म सम्पादयामि स्वाहा अस्याग्नेः वेदव्रतचतुष्टयं सम्पादयामि स्वाहा अस्याग्नेः समावर्तन स्नातकं सम्पादयामि स्वाहा अस्याग्नेः विवाहं सम्पादयामि स्वाहा ब्राह्मणदेवाय स्वाहा श्रीशिरोदेवाय स्वाहा भ्रूमशिखादेवाय स्वाहा वैकवदेवाय स्वाहा अस्याग्नेः नामकरणं सम्पादयामि स्वाहा अस्याग्नेः चौलकर्म सम्पादयामि स्वाहा अस्याग्नेः उपनयनं सम्पादयामि स्वाहा अस्याग्नेः वेद उपाकर्म सम्पादयामि स्वाहा अस्याग्नेः वेदव्रतचतुष्टयं सम्पादयामि स्वाहा अस्याग्नेः समावर्तन स्नातकं सम्पादयामि स्वाहा अस्याग्नेः विवाहं सम्पादयामि स्वाहा।